ऋणविमोचना नृसिंहस्तोत्रम् ध्यानम्। वागीशा यस्य वदने लक्ष्मीर्यस्य च वक्षसि यस्यास्ते हृदये संवित्तं नृसिंहमहं भजे। अथ स्तोत्रम्। देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्कं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। आन्त्रमालाधरं शङ्खचक्राब्जायुधधारिणीं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं कद्रोजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्विदिग्भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदा श्रीशं दैत्येश्वरविधारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। क्रूरग्रहैपीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। इत्थं यः पठते नित्यं ऋणविमोचनसिद्धये अनृणो जायते शीघ्रं धनं विपुलमाप्नुयात्। सर्वसिद्धिप्रदं नृणां सर्वैश्वर्यप्रदायकं तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा। इति श्री नृसिंहपुराणे ऋणविमोचना नृसिंहस्तोत्रम्। ऋणविमोचना नृसिंहस्तोत्रम् ध्यानम्। वागीशा यस्य वदने लक्ष्मीर्यस्य च वक्षसि यस्यास्ते हृदये संवित्तं नृसिंहमहं भजे। अथ स्तोत्रम्। देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्कं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। आन्त्रमालाधरं शङ्खचक्राब्जायुधधारिणीं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं कद्रोजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्विदिग्भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदा श्रीशं दैत्येश्वरविधारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। क्रूरग्रहैपीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। इत्थं यः पठते नित्यं ऋणविमोचनसिद्धये अनृणो जायते शीघ्रं धनं विपुलमाप्नुयात्। सर्वसिद्धिप्रदं नृणां सर्वैश्वर्यप्रदायकं तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा। इति श्री नृसिंहपुराणे ऋणविमोचना नृसिंहस्तोत्रम्। ऋणविमोचना नृसिंहस्तोत्रम् ध्यानम्। वागीशा यस्य वदने लक्ष्मीर्यस्य च वक्षसि यस्यास्ते हृदये संवित्तं नृसिंहमहं भजे। अथ स्तोत्रम्। देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्कं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। आन्त्रमालाधरं शङ्खचक्राब्जायुधधारिणीं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं कद्रोजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्विदिग्भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदा श्रीशं दैत्येश्वरविधारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। क्रूरग्रहैपीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये।
इत्थं यः पठते नित्यं ऋणविमोचनसिद्धये अनृणो जायते शीघ्रं धनं विपुलमाप्नुयात्। सर्वसिद्धिप्रदं नृणां सर्वैश्वर्यप्रदायकं तस्मात् सर्वप्रयत्नेन पठेत् स्तोत्रमिदं सदा। इति श्री नृसिंहपुराणे ऋणविमोचना नृसिंहस्तोत्रम्।